श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् षोडशः सर्गः उषसि गोदावर्या स्नातुकामो लक्ष्मणः सीतारामाभ्या प्रचलन् पर्यागतम् हेमन्त संवर्ण्य स्मृत भरतवृत्तः कैकेयीमुपालभतम् उपालभते तदसहमानो रामस्य प्रतिषिद्य भरतं प्रशंसति गोदातीरमनुगतास्ते स्नात्वोपातिष्ठन् वसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्वयपाये हेमन्तऋतुरिष्टः प्रवर्तत स कदाचित् प्रभातायां शर्वर्यां रघुनन्दनः प्रययावभिषेकार्थं रम्यां गोदावरीं नदीम् कलशहस्तस्तु सीतया सह वीर्यवान् पृष्ठतोऽनुव्रजन् भ्राता सौमित्रिरिदमब्रवीत् अयं सकालः सम्प्राप्तः प्रियो यस्ते प्रियं वद अलङ्कृतैवा भाति येन संवत्सरशुभः निहारपरुषो लोकः पृथिवी सस्य मालिनी जलान्यनुपभोग्यानि सुभगो हव्यवाहनः नवाग्रयन पूजाभिराम अभ्यर्च्य पितृदेवताः कृताग्रयणकाः काले सन्तो विगत कल्मषाः प्राज्यकामा जनपदाः सम्पन्नतर गोरसाः विचरन्ति महीपाला यात्रार्थं विजिगीषवः सेवमाने दृढं सूर्ये दिशमन्तकसेवितां विहीनतिलकेन स्त्री नूतराम् देव प्रकाशते प्रकृत्या हिमकोशाढ्यो दूरसूर्यश्च साम्प्रतं यथार्थनामासु व्यक्तं हिमवान् हिमवान् गिरिः अत्यन्तसुखसञ्चारा मध्याह्ने स्पश्यतः सुखाः दिवसा सुभगा दिव्याश्छाया सलिलदुर्भगाः मृदु सूर्या सुनिहाराः पटुशीता समाहिताः शून्यारण्या हिमध्वस्ता दिवसा भान्ति साम्प्रतम् निकृताकाशशयनाः पुष्यनीता हिमारुणाः शीतवृद्धतरायामास्त्रिया मायान्ति साम्प्रतम् रविसंक्रान्त सौभाग्यस्तुषारा तुषारारुणमण्डलः निःश्वासान्त इवादर्शश्चन्द्रमान प्रकाशते ज्योत्स्ना तुषारमलिना पौर्णमास्यां न राजते सीतेव चात पश्यामा लक्ष्यते न च शोभते प्रकृत्या शीतलस्पर्शो हिमविदश्च साम्प्रतं प्रवाति पश्चिमो वायुः काले द्विगुणशीतलः बाष्पपच्छन्नान्यरण्यानि गोधूमवन्ति च शोभन्ते अभ्युत्थिते सूर्ये नदद्भिः क्रौञ्चमासारसैः स्वर्जूरपुष्पाकृतिभिः शिरोभिः पूर्णतण्डुलैः शोभन्ते किञ्चिदालम्बाः शालयः कनकप्रभाः मयूखैरुपसर्पसर्भद्भिर्हिमनीहारसंवृतैः दूरमप्युदितः सूर्यः शशाङ्क इव लक्ष्यते आग्राह्य वीर्यस् पूर्वाह्ने मध्याह्ने स्पश्यतः सुखः संसक्तः किञ्चिदा पाण्डुरातपः शोभते क्षितो अवश्याय निपातेन किञ्चित् प्रक्लिन्न शाद्वला वनानां शोभते भूमिर्निविष्टतरुणातपा स्पृशन् सुविपुलं शीतम् उदकम् द्विरतः सुखम् अत्यन्त अत्यन्त अत्यन्त
अत्यंत तृषितो वन्यः प्रतिसंहरते करम् एते हि समुपासीना विहका जलचारिणः नावगाहन्ति सलिलम् अप्रगल्भायिवाहवम् अवश्यायत मोनद्धा निहारत मसावृताः प्रसुप्ता इव लक्ष्यन्ते विपुष्पा नर वनराजयः बाष्पसञ्चन्न सलिला ऋतविज्ञेयसारसाः हिमार्द्रवालुकास्तीरैः सरितो भान्ति साम्प्रतं तुषारपतनाच्चैव मृदुत्वात् भास्करस्य च शैत्यादकाग्रस्तमपि प्रायेण रसवज्ज्वलम् रसवज्जलं जराग्निर्जरितैः पत्रैः शीर्णकेसरकर्णिकैः हिमद्वस्ता न भान्ति कमलाकराः अस्मिन् सुपुरुषव्याघ्रकाले दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतः पुरे त्यक्त्वा राज्यं न राज्यं च मानं च भोगांश विविधान् बहून् तपस्वी नियताहारः शीते महीतले सोऽपि वेलामिमां नूनम् अभिषेकार्थमुद्यतः वृत्तः प्रकृतिभिर्नित्यं प्रयाति सरयूं नदीम् अत्यन्तसुखसंवृद्धः सुकुमारो हिमादितः कथं त्वपररात्रेषु सरयूमवगाहते पद्मपत्रे क्षणश्यामः श्रीमान् निरुदरो महान् धर्मज्ञ सत्यवादी च हीनिषेधो जितेन्द्रियः प्रियाभिभाषी मधुरो दीर्घबाहुररिन्दमः संत्यज्य विविधान् सौख्यान् अनार्यं सर्वात्मना श्रितः जितस्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्थमपि तापस्ये यत्त्वा मनु विधीयते न पित्रम् अनुवर्तन्ते मातृकं द्विपदा इति ख्यातो लोकप्रवादोऽयं भरतेनान्यथा कृतः भर्ता दशरथो यस्यास्साधुश्च भरतस्तुतः कथं नूनाम्बा कैकेयी तादृशी क्रूरदर्शिनी इत्येवं लक्ष्मणे वाक्यं स्नेहात् ददति धार्मिके परिवादं जनन्यास्तमसन्तमस्तम् असहन् राघवो ब्रवीत् न तेऽम्बा मध्यमातात गर्हितव्या कदाचन तामेवेक्ष्वाकुना तस्य भरतस्य कथां कुरु निश्चितैव हि मे बुद्धिर् वनवासे दृढव्रता भरतस्नेहसन्तप्ता बालिशीक्रियते पुनः संस्मराभ्यम् अस्य वाक्यानि प्रियाणि मधुराणि च द्रुह्याण्य मृतकल्पानि मनः प्रह्लादनानि च कदा ह्यहं समेष्यामि भरतेन महात्मनां शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवं विलपन्स्तत्र प्राप्य गोदावरीं नदीं चक्रेऽभिषेकं काकुत्स्थः सानुजः सह सीतया तर्पयित्वा तसलिलैः तैः पितॄन् दैवतानपि स्तुवन्ति स्मोदितं सूर्यं देवताश्च तथा नगाः कृताभिषेकः सरराजरामः सीता द्वितीयः सह लक्ष्मणेन कृताभिषेकः त्वगराजपुत्र्या रुदस् भगवानिवेशः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षोडशः सर्गः।